पराशरात्मजं वन्दे सुतनाथं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्मसंसारवर्जनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैष्णवायन उवाच श्रुत्वा धर्मानशेषेण भावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तं ब्रह्मचक्रप्राप्युयमानवाशुभं को धर्मः सर्वधर्माणां भवतः परमो मदः किं जगन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवर्णाम सहस्रेण पुरुषः सदोदितः तमेव चार्ययन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यं च यजमानश्चमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो नरः यद्भक्त्या पुण्डरीकाक्षं स्तवैरध्यैर्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो ययज्ञः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगाक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शतभावभयापहम् यानि नामानि गौणानि विज्ञातानि महात्मनः ऋषिभिः परिगीतानि तानि पश्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टुप्तदा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य साङ्ख्यत्वे विनियुज्यते विष्णुं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीभगवान् सोत्तमान् अनुष्टुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुर्विबीजं देवकी नन्दनस्तस्तेति शक्तिः उद्भवस्तो नमो देवैति परमो मन्त्रः शङ्करनन्दकीर्तकीर्तिकीर्तकम् सार्धदण्डागदादारियसं तदाङ्कपाणिरक्षोभ्यैति नेत्रं त्रिसामासामयस्सामेति कवचम् आनन्दं परब्रह्मेति योनिः मृदुस्वदर्शनकाल इति निर्बन्धः श्रीविश्वरूप इति ध्यानम्
श्री महाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदम्बत्प्रदेशे सुषुमणिविलसत्सैकते मौक्तिकानां मालाकृत्कासनस्तस्फटिकमणिमौक्तिकमण्डिताङ्गः शुभ्रैरभ्रैरभद्रैरुमैर्विरचितैर्मुक्तिकैशवर्षैः आनन्देन भूपालो यस्य नाभिर्नियतमुदनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोजो मुहमदहनो यस्य भास्कर्यमग्निः अन्तस्थं यस्य विश्वं सुरनरकरवो भोगगन्तर्वशक्यैः चित्रं रम्यते तं त्रिभुवनवसुतं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् श्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्यो वेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानाम् आदिभूताय भूपते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकलीलकुण्डलं सबीकवक्त्रं सरसीरुहेषणं सहायवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायकाक्षमलकृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सख्यभामाभ्यां सहितं कृष्णमाश्रये विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतभृद्भूतभृद्भावो भूतात्मा भूतवाहनः भूतात्मा परमात्मा च भूतानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदामेता प्रधानः पुरुषेश्वरः नारसिंहवमुश्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्ताणोर्भूतादिर्निधिरव्ययः सम्भवो भावनो भक्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो परप्रभुः विश्वकर्मा मनुष्यस्ता स्थविष्ठस्तविरो ध्रुवः आग्राह्यशाश्वतः कृष्णो लोहिताक्षक्षदानः प्रभुरसिकचतुर्दाय पवित्रं मङ्गलं फलम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी तन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेन्द्रा प्रजाभवः अगः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषभावेयात्मा सर्वयोगविनिश्चितः वसुर्वसुमना सत्यः समात्मा संविदः समः
अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो मौशिरावक्रो विश्वयोनिष्ठिरः अमृतः शाश्वतस्थाणुर्मलारोहो महातपः सर्वगः सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्याङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्युगः चतुर्थं चतुर्भुजः प्रायिष्णुर्भोजनं भोक्ता सविष्णुर्जगदादिजः अनहोमितयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः सुचिरोचिरः अतीन्द्रः सङ्ग्रहः सङ्गो दृढात्मा नियमो यमः वेदो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवहुः श्रीमान् अमेयात्मा महाधृतिः महेश्वासो महीभक्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्बतिः मरीचिन्द्रमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः पद्मनाभः प्रजापतिः अमृतः सर्वदृक्सिंहः सङ्गाता सन्धिमान् शिलः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो दामः सत्यः सत्यपराक्रमः निमिषो निमिषः सत्त्रिवाचस्पतिर्गालिः अग्रणीर्ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमुद्रा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्धनः अगः संवत्सरो वह्नि मणियोधरणीधरः सुप्रसादप्रसन्नात्मा विश्वबुद्धिगुः सत्कर्ता सद्गुणः साधुर्जन्मुर्नारायणो नरः असङ्ख्यो प्रमेयात्मा विशिष्टः शिष्टदृष्टिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषावी वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविधश्रुतिसागरः सुभुजो दुर्धरो वाग्मीर्महेन्द्रो वसुजो वसुः नैकरूपो बृहद्रूपः श्रीविष्टः प्रकाशनः ओजस्तेजो दुरिधरः प्रकाशात्मा प्रतापनः रुद्रस्पन्दाक्षरो मन्त्रसंज्ञास्करद्युतिः अमृतांशुपरो भानो रसबिन्दुः सुरेश्वरः औषधं जगदस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नादः भवनः पावनो नलः कामः कामकृत्कान्तः कामप्रदाप्रभुः युगादिकृद्युगावर्थो नैकमायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्रदिनन्ततिः इष्टो विशिष्टशिष्टेष्टः शिखण्डी नरुषो वृषः क्रोधः क्रोधवृत्तर्ता विश्वबाहुर्महीधरः अच्युतः परितः प्राणः प्राणदो वासमानुजः अवामहिरयसानाम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर्आदिदेवो धनुधरः अशोकस्तारणस्तारः शूरः शौरिजगदीश्वरः अनुकूलः सदा वक्तः पद्मीवर्णविवेक्षणः पद्मनाभो रवीन्द्राक्षः पद्मगर्भः शरीरकृत् महद्भिर्वृद्धो ब्रह्मात्मा महाक्षो गरुडध्वजः
अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिदयः वृक्षरो लोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमितासनः उद्भवतो गणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता निरर्ता गमनो भुवः व्यवसायो व्यवस्थानः संस्थानस्थानतो ध्रुवः फलद्विफलमस्पष्टः पुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयोनयः वीरस्तन्महाविष्णो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रभुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरनोर्चः मृदुसुदर्शनः कालः परमेष्टिः परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थापनस्थानो प्रमाणं बीजमव्ययम् आर्द्रो नद्रो महाकोशो महाभोगो महाधनः अनिर्विण्णः सविष्णुर्ब्रह्मयोगो महामहः नक्षत्रनेमि नक्षत्रिक्षणः यज्ञयुज्यो महेजस्त्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् मनोहरोदितक्रोधो वीरबाहुविदारणः स्वापनस्वसोऽव्यापी नैकर्मानैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदक्षरमक्षरम् अभिज्ञाता सरस्रांशो विधाता कृतलक्षणः कपस्तिनेमि सस्वस्थः सिंहो बोधमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरोगो विधिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभूभोक्ता कविद्रो भूरिदर्शनः सोमभोजोपसोमः गुरुसत्तमः विनयोदयसन्दो दासाहस्तात्मदाम्बरिः जीवो विनयिता साक्षी मुकुन्दो विदविक्रमः अम्भो निधिरनन्दात्मा महोदययोटलः अजो महाश्वस्वाभाव्यो निरामिन्द्रप्रमोदनः आनन्दो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिकविराचार्य कृतज्ञो वेदनीपतिः त्रिपुरस्थितसाध्यक्षो महाशृङ्गकृतातकृत् महावराहो गोविन्दसुरेशनकनकान्तदिः भूयो कलियो दहनो गुप्तश्चक्रकलालयः मेघास्वामो निरकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सविष्णुर्गतिसप्तमः सुलङ्गाकण्डपरशुर्दारुणो जगणप्रदः दिवस्पतिसर्वयुज्यासो वाचस्पतिरयोनिजः निर्माणं मेषजं विशत् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्सत्तं कुवलयोशयः गोहितो गोपते गोप्ता वृषभाक्षो वृषप्रियः अनिरुद्धो निरुद्धात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधरश्रीवासः श्रीधर श्रेयः श्रीमान् लोकत्रयाश्रयः
स्वच्छसङ्गस्सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विधिरात्मा विधेयात्मा सत्कीर्तिचिह्नसंशयः पुरीर्नः शाश्वतश्चाक्षुरनीशः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अनिरुद्धो विशुद्धात्मा विशोधनः अनिरुद्धो प्रकृतविक्रमः कालनेमिभावीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः कामदेव कामबालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णु वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेज महोरगः महाक्रतुः महायज्ञो महाहरिः सर्वस्तवप्रियस्तोत्रं हृदि स्तोतारणप्रियः पूर्णपूर्णयिता पुण्यकीर्तिरनामयः वसुप्रदो वासुदेवो वसुर्वसुमनाहरिः सत्सति सत्कृति सत्ता सद्बुद्धि सत्परायणः शूरसेनो यजुश्रेष्ठः सन्निवाससत्यामनः भूतावासो वासुदेवः सर्वासुरयो नमः दर्भः दर्पदो दृप्तो दुर्धरो दामराजितः विश्वमूर्तिर्महामूर्तिर्दीर्घमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्तिश्चलाननः एकोनैकसवक्त्रमनुत्तमम् लोकबन्धुरो वरवनाथो मानवो भक्तवत्सलः स्वर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गतिः वीरभाविषमशून्यो कृताशीलचलाचलः आमानिमानदो मान्यो लोकस्वामी त्रिलोकधृ सुमेधामेधजोधन्यः सत्यमेधाधराधरः तेजो वृषो द्विरः सर्वशस्त्रप्रदाधरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रहः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकवान् समागतो हिरण्यात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सन्नुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वाजसनशृङ्गिन्दयन्तः सर्वविजयः सुवर्णबिन्दुरशोभ्यः सर्ववागीश्वरेश्वरः महाभृतो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दर कुण्ड पर्जन्य पावनो निलः अमृतासोऽमृतवपुः सततज्ञः सर्वतोमुखः सुरः सुरसंसिद्धः सत्कृतिः शत्रुतापनः नयतो दोमलो साकच्चान्मयानशुतजनः सहस्राच्यः सप्तदिग्वः सप्तैधा सप्तवाहनः अमूर्तिरनभोजिन्यो भयकृद्भयनाशनः अनुग्रहस्थूलो गुणवृन्निर्गुणो महान् अभिरसतिरसाशक्राक्तवशोवंशवर्धनः भारकृत्कलितो योगी योगी सर्वकामतः आश्रमश्रवणक्षामः सुवर्णो वायुवाहनः धरो धनुर्वेदो दण्डो रमयितारमः
अपराजितः सर्वसहो निरन्तारि नमो यमः सात्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियाघोरः प्रियकृत्प्रीतिवर्धनः विहाय सखिर्ज्योतिः सुमुषिस्फुरबुद्धिः रविर्विलोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विघ्नः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनः कविरव्ययः स्वस्ति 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 दक्षिणः अरौद्रौ पुण्डरी चक्रे विक्रमोऽभिशासनः शब्दादिकः शब्दसरः शिशिरः सर्वरीकरः अक्रूरव्येषलो दक्षो दक्षिणक्षमिहावरः विद्वत्वमो वीरवयः पुण्यश्रवणकीर्तनः उद्धारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरकारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो नन्दश्रीविदमन्युर्भयावहः चतुरश्रो कबीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूद्भवो लक्ष्मी सुवीरो रुचिरायतः जयनो जनजन्मानिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासप्रजागरः ऊर्ध्वगस्तत्पदाचारः प्राणदः प्रणवप्रणः प्रमाणं प्राणनिलयः प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरादिनः ऊर्ध्वगस्तस्तरस्तारः सविता प्रवितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाको यज्ञवाहनः यज्ञकृत्यज्ञकृत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तर्कृत्यज्ञमन्नादयेव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकीनन्दनः स्रष्टा श्रीसखापनासनः शङ्खवृन्दकी चक्री सागरगङ्गागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो नमः इति वनमाली गदी शाङ्गी शङ्गी चक्री चनन्दकी श्रीमानारायणो विष्णु वासुदेवो विरक्ष्यतु वनमाली गदी शाङ्गी शङ्गी चक्री चनन्दकी श्रीमानारायणो विष्णुर्वासुदेवो विरक्ष्यतु वनमाली गदी शाङ्गी शङ्गी चक्री चनन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु नमः इति गन्धीकनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं यष्टं शृणुया नित्यं यश्चाभिहरिकीर्तये नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेण समानवः वेदान्तको ब्राह्मणश्च क्षत्रियो विजयी भवेत् वैश्योधनसमृद्धस्य शूद्रसुभमाप्नुयात् धर्माद्धि प्राप्नुयात् धर्मम् अर्थाद्धि चाप्नुयात् कामानवाप्नुयात् कामे प्रजाद्धि चाप्नुयात् प्रजा भक्तिमान्यः सदोषाय शुचिसहस्रमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तये यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यनुभो द्युतिमान् लोकात् मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतावन्नः आपदः
दुर्गानाथरस्यासु पुरुषः पुरुषोत्तमम् सुवर्णाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मध्यो वासुदेवपरायणः सर्वपापविरुद्धात्मा याति ब्रह्मसनातनम् वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानं श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुखशान्ति श्रीहृदिस्मृतिकीर्तिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे पङ्क्तिशो पूर्वमहोदधिः वासुदेवस्य वीर्येण विदितात्मनः ससुरासुरगन्धर्वं सयक्षोदराक्षसं जगद्विजयभक्तकेतं कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं हृदि वासुदेवात्मान्याहो क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरक्षतः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणो भवन् योगो ज्ञानं तदा साम्यं विद्या शिल्पादि कर्म च वेदशास्त्राणि विज्ञानं वेदः सर्वं जनार्दनात् एको विष्णुर्महद्भूतं मृगलोकानिलयेशः त्रिलोकाव्याप्यभूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेत् इच्छेत् पुरुषश्रेयः प्राप्तुं शुभानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् नमः अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुलोचना भक्तानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डवः सोममेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयो नम इति व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तु ते नमः इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ओं नमः इति ब्रह्मोवाच नमोऽस्तु अनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाधवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमो नमः इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूते ध्रुवानीर्ममः श्रीभगवानुवाच अनन्या सिन्धर
कीर्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं महाम्यहम् पवित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णा शिथिलाश्च वीता वर्तमाना संकीर्तनारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैव बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यस्य सकलं परस्मै नारायणायेति समर्पयामि शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते नमस्ते गरुडारूढे ढोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोऽस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोऽस्तुते सिद्धिबुद्धिप्रदे देवी मुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोऽस्तुते आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तुते स्थूलसूक्ष्मे महारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तुते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोऽस्तुते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोऽस्तुते महालक्ष्म्यष्टकस्तोत्रं यः पठे भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककालं पठे नित्यं महापापविनाशनं विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मी भवे नित्यं प्रसन्ना वरदा शुभा।